संस्कृत ईपीजी पाठशालायां भवतां सर्वेषां स्वागतम्। मम नाम रमेश कुमार पाण्डेयः। अहं श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य कुलपतिः। अद्य अस्मिन् पाठे ध्वन्यालोकस्य चतुर्थोद्योतः तत्रापि अर्थानन्त्यम् इति विषयम् अधिकृत्य वयं किञ्चित् विमृशामः। तत्र रामायणाङ्गिरसविवेचनं महाभारताङ्गिरसविवेचनं च द्वे तत्त्वे वर्तेते। अत्र ये मुख्याः विषयाः सन्ति तेषु आदौ प्रस्तावना, अर्थानन्त्याय रसादिमयव्यङ्ग्याद्यवधानता, रामायणाङ्गिरसविवेचनं, महाभारताङ्गिरसविवेचनं, महाभारते वैराग्यमोक्षादिनिरूपणम्, अंगिरसाद्याश्रयेण काव्ये नवार्थलाभः, गुणीभूतव्यङ्ग्यसमाश्रयान् न काव्यार्थविरामः, अर्थानन्त्यं केवलं व्यङ्ग्ये नैव न भवति वाच्यस्यापि भवति, अवस्थादेशकालादितः इमे सर्वेपि विषया अद्य अस्मिन् पाठे विवेचनीयाः सन्ति। तत्र आदौ प्रस्तावना प्रस्तूयते। प्राक्तनकविवर्णितपद्यस्य भावम् अनुद्धृत्य पश्चाद्वर्ती कविः रचनां करोति। तदा तस्मिन् कवौ प्रतिभा विद्यते चेत् तर्हि प्राक्तनादपि रमणीयतरं पद्यं रचयति। अस्मिन् पाठे रामायणमहाभारतयोः अङ्गिरसविवेचनं प्रबन्धध्वनिदिशा महत्त्वपूर्णम् अस्ति। अत्र अर्थानाम् आनन्त्यं विशेषरूपेण प्रतिपादितं विद्यते। अर्थानन्त्याय रसादिमय व्यङ्ग्याद्यवधानता, व्यङ्ग्यव्यञ्जकभावानां विविधप्रकारसम्भवेपि नूतनार्थप्राप्तये कविः रसादिमय व्यङ्ग्यव्यञ्जकभावसन्निवेशे सावधानो भवत्विति भावनया पुनः पुनरुक्तमपि सारतया अत्रोच्यते। ध्वन्यालोककारः स्वयमेव लिखति यत् अत्र पुनः पुनरुक्तमपि सारतया इदम् उच्यते। व्यङ्ग्यव्यञ्जकभावेऽस्मिन् विविधे सम्भवत्यपि रसादिमय एकस्मिन् कविः स्यादवधानवान्। अस्मिन्नर्थानन्तहेतौ व्यङ्ग्यव्यञ्जकभावे शब्दानां सम्भवत्यपि कविः अपूर्वार्थलाभार्थी रसादिमये एकस्मिन् व्यङ्ग्यव्यञ्जकभावे यत्नादवदधीत रसभाव तदाभासादिरूपे हि व्यङ्ग्ये तद्व्यञ्जकेषु च यथा निर्दिष्टेषु वर्णपदवाक्यरचना प्रबन्धेषु अवहितमनसः कवेः सर्वम् अपूर्वं काव्यं सम्पद्यते। तथा च रामायणमहाभारत इत्यादिषु सङ्ग्रामादयः पुनः पुनः अभिहिता अपि नवनवाः प्रकाशन्ते। रसभाव तदाभासरूपव्यङ्ग्ये तथा च तद्व्यञ्जकेषु वर्णपदवाक्यरचनाप्रबन्धेषु सावधानचेतसः कवेः समग्रं काव्यमेव नूतनं भवति। यथा रामायणमहाभारतादिषु युद्धादिवर्णनं मुहुः मुहुः कृतं तथापि तन्नूतनम् अनुभूयते। ध्वन्यालोकस्य मूलपाठो यथा प्रबन्धे चाङ्गिरस एक एव उपनिबद्धमानः अर्थविशेषलाभं छायातिशयं च पुष्णाति। कस्मिन्नेवेति चेत् यथा रामायणे यथा वा महाभारते। रामायणे हि करुणो रसः स्वयम् आदिकविना सूत्रितः। शोकः श्लोकत्वमागतः इत्येवं वादिना निर्व्यूढश्च स एव सीतात्यन्तवियोगपर्यन्तमेव स्वप्रबन्धम् उपरचयता। बहुषु अङ्गभूतेषु रसेषु सत्स्वपि सम्पूर्णे प्रबन्धे चैक एवाङ्गी व्यापकः प्रधानो रसो निष्पद्यमानः अर्थविशेषलाभं वाच्ये अर्थे वैशिष्ट्यं च छायातिशयं सौन्दर्यातिशयं च पुष्णाति आदधाति। यथा कुत्रास्ति चेत् पृच्छते यथा रामायणे वाल्मीकिविरचिते रामायणे यथा वा महर्षिद्वैपायनव्यासविरचिते महाभारते तत्र रामायणे शोकः करुणरसस्य स्थायी भावः श्लोकत्वम्
काव्यत्वम् आगतः, काव्यरूपेण प्रकटितः इत्येवं वादिना स्वयमेव आदिकविना वाल्मीकिना सूत्रितः सम्पूर्णे प्रबन्धे रामायणे व्यापकत्वेन व्यवस्थापितः। तं स्वप्रबन्धं रामायणं सीतापरित्यागजन्य निरवधिवियोगावसानं निर्मीयमाणेन तेन स एव करुणो रसो निर्व्यूढो निर्वाहं प्रापितः समाप्तिं नीतः इत्याशयः। महाभारतेऽपि शास्त्रकाव्यच्छायान्वयिनि वृष्णिपाण्डव विरसावसान वैमनस्य दायिनीं समाप्तिम् उपनिबध्नता महामुनिना वैराग्यजनन तात्पर्यं प्राधान्येन स्वप्रबन्धस्य दर्शयता मोक्षलक्षणः पुरुषार्थः शान्तो रसश्च मुख्यतया विवक्षा विषयत्वेन सूचितः। एतच्चांशेन विवृतमेवान्यैः व्याख्याविधायिभिः स्वयमेव चैतदुद्गीर्णमहामोहमग्नमुज्जीहर्षता लोकमतविमलज्ञानलोकदायिना लोकनाथेन यथा यथा विपर्येति लोकतन्त्रमसारवत् तथा तथा विरागोऽत्र जायते नात्र संशयः इत्यादि बहुशः कथयता। ततश्च शान्तो रसो रसान्तरैर्मोक्षलक्षणः पुरुषार्थः पुरुषार्थान्तरैः तदुपसर्जनत्वेन अनुगम्यमानः अंगित्वेन विवक्षा विषय इति महाभारततात्पर्यं सुव्यक्तमेवावभासते। अंगांगिभावश्च यथा रसानां तथा प्रतिपादितमेव विद्यते। पारमार्थिकान्तः तत्त्वानपेक्षया शरीरस्येवाङ्गभूतस्य रसस्य पुरुषार्थस्य च स्वप्राधान्येन चारुत्वम् अपि अविरुद्धं। धर्मे ह्यर्थे च कामे च मोक्षे च भरतर्षभ यदिहास्ति तदन्यत्र यन्नेहास्ति न तत्क्वचित्। महाभारत कथ्यंश सूचिकेयम् अभ्युक्तिः। अतो महाभारतं शास्त्रस्य काव्यस्य छाया संयुक्तं। महाभारतेऽपि वृष्णवो यादवाः पाण्डवाश्च युधिष्ठिरादयस्तेषां यद्विरसम् अशोभनम् अवसानं यादवानां च परस्परं युद्धेन पाण्डवानां च महाप्रस्थानमार्गे असामर्थ्यवशात् पतनेन यो विनाशः तेन वैमनस्यं सकलसांसारिकवैभववैराग्यं तदतीत्यैवं शीलानां समाप्तिं ग्रन्थावसानम् उपनिबध्नता रचयता महामुनिना कृष्णद्वैपायनेन महर्षिणा व्यासेन स्वप्रबन्धस्य महाभारतस्य प्राधान्येन मुख्यतया वैराग्यजननमेव तात्पर्यं परमप्रयोजनभूतमर्थं दर्शयता प्रकटयता मोक्षो लक्षणं यस्य मोक्षरूपः पुरुषार्थः तन्मूलः शान्तश्च रसो सर्वप्राधान्येन अंगित्वेन विवक्षा विषयरूपेण सूचितः प्रकाशितः। अन्यैर्व्याख्याकारैरपि अंशतः इयमेव व्याख्या कृता। लोकं तमोभावात् उद्धर्तुं विमलज्ञानदात्रा लोकनाथेन प्रोक्तं यथा यथा अयं लोकप्रपञ्चः असारवान् मिथ्या प्रतीयते तथा तथा इमं लोकप्रपञ्चं प्रति विरागः उत्पद्यते। अतो अन्यरसैः अनुगम्यमानो मोक्षरूपपुरुषार्थः एव प्राधान्येन विवक्षा विषयो महाभारतस्य तात्पर्यं प्रतीयते। अतो महाभारतं शान्तरसप्रधानं विद्यते। ध्वन्यालोकस्य मूलपाठो यथा ननु महाभारते यावान् विवक्षा विषयः सोऽनुक्रमण्यां सर्व एवानुक्रान्तो न चैव तत्र दृश्यते। प्रत्युत सर्वपुरुषार्थप्रबोधहेतुत्वं सर्वरसगर्भत्वञ्च महाभारतस्य तस्मिन्नुद्देशे स्वशब्दनिवेदितत्वेन प्रतीयते। अत्रोच्यते सत्यं शान्तस्यैव रसस्यांगित्वं महाभारते मोक्षस्य च सर्वपुरुषार्थेभ्यः प्राधान्यम् इत्येतन् न स्वशब्दाभिधेयत्वेन अनुक्रमण्या दर्शितं तु व्यङ्ग्यत्वेन। भगवान् वासुदेवश्च कीर्त्यतेऽत्र सनातनः इत्यस्मिन् वाक्ये अनेन हि
अयमर्थो व्यङ्ग्यत्वेन विवक्षितो यदत्र महाभारते पाण्डवादिचरितं यत् कीर्त्यते तत्सर्वम् अवसानविरसं विद्याप्रपञ्चरूपञ्च परमार्थसत्यस्वरूपस्तु भगवान् वासुदेवोऽत्र कीर्त्यते। तस्मात् तस्मिन्नेव परमेश्वरे भगवति भवत भावितचेतसो मा भूत् विभूतिषु निःसारासु रागिणो गुणेषु वा नय विनय पराक्रमादिषु अमिषु केवलेषु केषुचित् सर्वात्मना प्रतिनिविष्टधियः तथा चाग्रे पश्यत निःसारतां संसारस्य इत्येवम् एवार्थं द्योतयत् स्फुटमिव अवभासते व्यञ्जकशक्त्या अनुगृहीतश्च शब्दः। एवं विधमेवार्थं गर्भीकृतं संदर्शयन्तः अनन्तरश्लोकाः लक्ष्यन्ते स हि सत्यम् इत्यादयः। प्रायशः शास्त्रकाराः सोद्भाविततत्त्वप्रतिपादने संभावितशङ्कां निराकरणपूर्वकं स्वसिद्धान्तं पुष्णन्ति। अतोऽत्र शङ्कते नन्नित्यादि अनुक्रमण्यां महाभारतस्य आदिपर्वण्येव वर्णनीयविषयानुक्रम प्रतिपादके अध्याये एतदिति महाभारततात्पर्यं सर्वपुरुषार्थप्रबोधनहेतुत्वं सर्वेषां धर्मादीनां पुरुषार्थानां प्रबोधस्य ज्ञानस्य हेतुत्वं साधनत्वं वा तस्मिन् उद्देशे तस्मिन् अनुक्रमणिकाध्याये स्वशब्दनिवेदितत्वेन यथा वेदयोगं सविज्ञानं धर्मोऽर्थः काम एव च धर्मार्थकामशास्त्राणि शास्त्राणि विविधानि च लोकयात्राविधानं च संभृतं दृष्टवान् ऋषिः इतिहासः स वैयाख्या विविधाः श्रुतयोऽपि च इह सर्वमनुक्रान्तमुक्तं ग्रन्थस्य लक्षणम् इत्यादि समादधाति अत्रोच्यते इत्यादि। व्यङ्ग्यत्वेन व्यङ्ग्यरूपेण व्यङ्ग्यतामेव विशदयति भगवान् इत्यादि भावितचेतसः आसक्तमनसः प्रतिनिविष्टधियः अत्यासक्तमनसः व्यञ्जकशक्त्या व्यञ्जनावृत्त्या अनुगृहीतो युक्तः गर्भीकृतं निगूढं दर्शयन्तः व्यञ्जनया प्रकाशयन्तः अनन्तरश्लोकाः ते यथा स हि सत्यमृतं चैव पवित्रं पुण्यमेव च शाश्वतं ब्रह्म परमं ध्रुवं ज्योतिः सनातनं यस्य दिव्यानि कर्माणि कथयन्ति मनीषिणः इत्यादयः। अयञ्च निगूढरमणीयोऽर्थो महाभारतावसाने हरिवंशवर्णनेन समाप्तिं विदधता तेनैव कविवेधसा कृष्णद्वैपायनेन सम्यक् स्फुटीकृतः। अनेन चार्थेन संसारातीते तत्त्वान्तरे भक्त्यतिशयं प्रवर्तयता सकल एव संसारिको व्यवहारः पूर्वपक्षीकृतो अध्यक्षेण प्रकाशते। देवतातीर्थतपः प्रभृतीनाञ्च प्रभावातिशयवर्णनं तस्यैव परब्रह्मणः प्राप्त्युपायत्वेन तद्विभूतित्वेनैव देवताविशेषाणाम् अन्येषाञ्च पाण्डवादिचरितवर्णनस्यापि वैराग्यजननतात्पर्यात् वैराग्यस्य च मोक्षमूलकत्वात् मोक्षस्य च भगवत्प्राप्त्युपायत्वेन मुख्यतया गीतादिषु प्रदर्शितत्वात् परब्रह्मप्राप्त्युपायत्वमेव परम्परया वासुदेवादि संज्ञाविधेयत्वेन चापरमितशक्त्यास्पदं परं ब्रह्म गीतादिप्रदेशान्तरेषु तदपिधानत्वेन लब्धप्रसिद्धमाथुर प्रादुर्भावानुकृत सकलस्वरूपं विवक्षितं न तु माथुर प्रादुर्भावांश एव सनातनशब्दविशेषितत्वात् रामायणादिषु चानया संज्ञया भगवन्मूर्त्यन्तरे व्यवहारदर्शनात् निर्णीतश्चायमर्थः शब्दतत्त्वविद्भिरेव निगूढरमणीयः व्यङ्ग्यः कविवेधसा कविरूपो वेदाः ब्रह्मा अथवा कवीनां वेदाः स्रष्टा यम् उपजीव्य कवयो जायन्ते। अनेन चार्थेन भगवती रागो जगति विरागः इति व्यङ्ग्यभूतेन संसारातीते संसारातीतम् अलौकिकं तस्मिन् तत्त्वान्तरे पुरुषोत्तमलक्षणे श्रीकृष्णे भक्त्यातिशयं प्रवर्तयता सकल एव सांसारिको व्यवहारः व्यापारस्तद्विषयीभूतः पदार्थश्च
पूर्वपक्षीकृतः असमीचीनत्वेन खण्डनार्हो अग्राह्यश्च कृतः न्यक्षेण प्रत्यक्षेण देवतातीर्थतपः प्रभृतीनां च प्रभावातिशयवर्णनं तस्यैव परब्रह्मणः प्राप्तेः उपायत्वेन तद्विभूतितत्वेनैव भगवतो विभूतेः अंशरूपेणैव यथोक्तं गीतायां यद्यद्विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा तत्तत्तेवावगच्छत्वं मम तेजोंशसंभवम् इति। देवताविशेषाणाम् अन्येषां च महाभारते पाण्डवादिचरितवर्णनस्यापि वैराग्यजननतात्पर्यात् वैराग्यस्य च मोक्षमूलकत्वात् मोक्षस्य च भगवत्प्राप्तिरूपायत्वेन मुख्यतया प्रामुख्येण गीतादिषु प्रदर्शितत्वात् परब्रह्मप्राप्त्युपायरूपत्वमेव ज्ञेयमिति। वासुदेवादिरूपेण प्रचलिता या संज्ञा अभिधानं तस्याः अविधेयरूपेण वाच्यार्थरूपेण तु यद्गीतादिषु अभिधानं संज्ञा तद्रूपेण लब्ध्वा प्रसिद्धिः ख्यातिर्येन तादृशं यथोक्तं गीतायां बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः। श्रीमद्भागवतेऽपि वासुदेवपरा वेदा वासुदेवपरा मखाः वासुदेवपरा योगा वासुदेवपराः क्रियाः मथुरायां भवो माथुरः स चासौ प्रादुर्भवो अवतारः तेनानुकृतं विडम्बितं सकलं स्वरूपं यस्य तादृशम् अपरिमितशक्त्याश्रयभूतं परब्रह्म एवांशिरूपं विवक्षितं वक्तुम् इष्टं न तु मथुरायां प्रादुर्भूतः अंशमात्रं कश्चित् आधुनिको वासुदेवः इति। यतः नित्यार्थकं सनातन इति पदं तस्य विशेषणत्वेन प्रयुक्तं भगवान् वासुदेवश्च कीर्त्यतेऽत्र सनातन इति। रामायणादिषु आदिपदेषु पुराणान्तरेष्वपि इति ग्राह्यम्। अनया संज्ञया वासुदेवरूपया भगवतो विष्णोः मूर्त्यन्तरे कपिलाद्यवतारान्तरे अपि व्यवहारदर्शनात् वासुदेवपदेन सनातनं ब्रह्मैव विवक्षितं भवतीति शेषः। तथा हि वाल्मीकीये रामायणे भगवतः कपिलस्यापि इयं संज्ञा प्रयुक्ता यस्येयं वसुधा कृत्स्ना वासुदेवस्य धीमतः महिषी माधवस्येषा स एव भगवान् प्रभुः इति। तदेवम् अनुक्रमणी निर्दिष्टेन वाक्येन भगवद्व्यतिरेकिणः सर्वस्य अनित्यतां प्रकाशयता मोक्षलक्षण एवैकः परः पुरुषार्थः शास्त्रनये काव्यनये तृष्णाक्षयपरिपोषलक्षणः शान्तो रसो महाभारतस्य अंगित्वेन विवक्षितः इति सुप्रतिपादितम्। अत्यन्तसारभूतत्वात् अयम् अर्थो व्यङ्ग्यत्वेनैव दर्शितो न वाच्यत्वेन। सारभूतो हि अर्थः स्वशब्दानभिधेयत्वेन सुतरां प्रकाशितः शोभाम् आवहति। प्रसिद्धिश्चेयम् अस्त्येव विदग्धविद्वत्परिषत्सु यत् अनियमतरं वस्तु व्यङ्ग्यत्वेन प्रकाश्यते न साक्षात् शब्दवाच्यत्वेन इति। तस्मात् स्थितमेतत् अंगीभूतरसाद्याश्रयेण काव्ये क्रियमाणे नवार्थलाभो भवति बन्धच्छाया च महती संपद्यते इति। तदेवं प्रकारेण अनुक्रमण्यामुक्तेन भगवतो भिन्नस्य सर्वस्य अनित्यत्वं प्रकटयता वाक्येन शास्त्रनये काव्यनये च महाभारतं शास्त्ररूपेण गृह्यते चेत् शास्त्रप्रणयिनां कृते मोक्षरूपः एवैकः पुरुषार्थः काव्यरूपेण गृह्यते चेत् काव्यरसिकानां कृते तृष्णानां क्षयः परित्यागः तेन सुखानन्दानुभवः तस्य परिपोषः उद्रेकः एव लक्षणं यस्य स तृष्णाक्षयजन्य सुख अनुभूतिरूपः शुद्धः आत्मानन्दरूपो यः शान्तो रसः स एव महाभारतस्य अंगित्वेन प्रधानत्वेन विवक्षितः प्रतिपादितः इति सुष्ठु प्रतिपादितम्। अत्यन्तसारभूतत्वात्
महाभारतग्रन्थप्रतिपाद्य महत्तम प्रयोजनरूपत्वात् अयं मोक्षरूपः पुरुषार्थः शान्तलक्षणो रसश्च व्यङ्ग्यत्वेनैव दर्शितः प्रकाशितो न तु वाच्यरूपेण वर्णितः। यतो हि सारभूतः प्रधानभूतोऽर्थो विषयः स्ववाचकशब्दैः अनभिधेयत्वेन अवाच्यत्वेन प्रकाशितो अभिव्यक्तः सुतरां शोभाम् आवहति, अपूर्वामेव विच्छित्तिं तनुते। तथा च विदग्धानां काव्यमर्मज्ञानां विदुषां शास्त्रतत्त्वविदाञ्च परिषत्सु गोष्ठिषु काव्यनये शास्त्रनये चेत्यर्थः। इयं प्रसिद्धिः सुतरां प्रसिद्धा रीतिः अस्त्येव यत् अभिमततरम् अभीष्टतमं वस्तु अर्थः व्यङ्ग्यत्वेन व्यङ्ग्यरूपेण व्यञ्जनया प्रकाश्यते निवेद्यते, न साक्षात् शब्दवाच्यत्वेन न वाचकशब्दैः अभिधेया। तस्माद् उक्तहेतोः एतत् स्थितं निर्णीतं यत् अङ्गीभूतरसाद्याश्रयेण रसादिकमेव प्राधान्येन अभिव्यङ्क्तुं क्रियमाणे काव्ये नवार्थलाभो भवति। प्रतिपद्यमानोऽर्थो नवनव एव भाति प्रतिभाति, बन्धच्छाया च महती सम्पद्यते, काव्यरचना च सुतरां चमत्कारं भजते इति। अतएव च रसानुगुणार्थविशेषोपनिबन्धम् अलङ्कारान्तरविरहेऽपि छायातिशययोगी लक्ष्ये दृश्यते। यथा मुनिर्जयति योगीन्द्रो महात्मा कुम्भसम्भवः येनैकचुलुके दृष्टौ तौ दिव्यौ मत्स्यकच्छपौ इत्यादौ। अत्र हि अद्भुतरसानुगुणमेकचुलुके मत्स्यकच्छपदर्शनं छायातिशयं पुष्णाति। तत्र हेकचुलके सकलजलधिसन्निधानादपि दिव्यमत्स्यकच्छपदर्शनम् अक्षुण्णत्वात् अद्भुतरसानुगुणतरम्। न चाक्षुण्णं हि वस्तु लोकप्रसिद्ध्यात् अद्भुतरसस्य एव अनुगुणं यावत् रसान्तरस्यापि तद्यथा सिज्जैरोमञ्चिज्जै वेवैरत्थातुलग्गपडिलग्गो सोपासो अज्जवि सुहवजेणासि बोलीणो। एतत् गाथार्थात् भाव्यमानाद् या रसप्रतीतिर्भवति सा त्वां स्पृष्ट्वा स्विद्यति रोमाञ्चते वेपते इत्येवं विधात् अर्थात् प्रतीयमानात्मना मनागपि नो जायते। यतो हि अङ्गीभूत रसाद्याश्रयेण काव्ये नवार्थलाभो बन्धच्छायोत्कर्षश्च भवति। अतो रसस्य अनुकूलो योऽर्थविशेषो व्यञ्जकरूपो वाच्यविशेषः तस्य निबन्धनं योजनम् अलङ्कारान्तरविरहे अपि लक्ष्ये काव्ये छायातिशययोगी शोभातिशयकारकं दृश्यते। उदाहरति योगीन्द्रो योगी श्रेष्ठः महात्मा मुनिः कुम्भसम्भवो घटयोनिः अगस्त्यो जयति सर्वोत्कर्षेण विद्यते। येन मुनिना एकचुलुके एकस्यां प्रसृतौ तौ प्रसिद्धौ हरेः अवतारभूतौ दिव्यौ अलौकिकौ मत्स्यकच्छपौ मीनकूर्मौ जलधिपानावसरे दृष्टौ अवलोकितौ। अत्र एकस्मिन् चुलुके विष्णोः अवतारभूत दिव्यमत्स्यकच्छप दर्शनमिति वाच्यनिबन्धनम्। अद्भुतरसस्य विभावत्वात् अनुगुणम् अनुकूलम् अतएव छायातिशयं चमत्कारप्रकर्षं पुष्णाति। यद्यपि तत्रैकचुलुके सकलसमुद्रसमावेशो व्यञ्जनया प्रतीयते, किन्तु पुनः पुनः वर्णननिरूपणादिना अतिशयलोकप्रसिद्धत्वात् अयमर्थो व्यङ्ग्यो वास्तु वाच्यो वा न तथा अद्भुतरसानुकूलो यथा अक्षुण्णत्वात्। कदापि अकृतवर्णननिरूपणादित्वात् दिव्ययोर्मत्स्यकच्छपयोर्दर्शनमिति वाच्योऽर्थः। यतः पिष्टपेषणन्यायेन पुनः पुनः वर्णननिरूपणादिविषयीभूतं वस्तु अर्थः अद्भुतम् अपूर्वमपि लोकपरिचयात् गोचरीभूतत्वात् नाश्चर्यकारी न विस्मयजनकं भवति। न चैतत्तथ्यम् अद्भुतरसमात्रे एव यावत् अन्यत्र रसेष्वपि चैतद्व्यापकमिति
दर्शयति, न चाक्षुण्यमित्यादि उदाहरति च सिज्जै इत्यपि। स्विद्यति रोमाञ्चति वेपते रथ्या तुलाग्रप्रतिलग्नः स पार्श्वोऽद्यापि सुभग तस्या येनास्यति गः। हे सुभग, तस्याः मतसख्याः येन पार्श्वेन रथ्यायां तुलाग्रेण काकतालीयेन अकस्मादित्यर्थः प्रतिलग्नः संस्पृष्टस्त्वम् अतिगोऽसि स तस्याः पार्श्वो अद्यापि स्विद्यति स्वेदयुक्तो भवति, रोमाञ्चते पुलकायते वेपते कंपते च। भाव्यमानात् विचार्यमाणात् सर्वथा क्षुण्णरूपादेतद्गाथा वाच्यार्थात् यथा च शृङ्गाररसप्रतीतिः शृङ्गाररसास्वादो भवति न सा तथा तत्प्रतीतिः अत्रैव व्यञ्जमानस्वरूपात्। सा त्वं स्पृष्ट्वा स्विद्यति रोमाञ्चति वेपते इत्येवं रूपात् मनागपि स्वल्पादपि जायते। तदेवं ध्वनिप्रभेदसमाश्रयेण यथा काव्यार्थानां नवत्वं जायते तथा प्रतिपादितम्। इदानीं विषयसङ्ग्रहः प्रस्तूयते। एवं प्रकारेण आनन्दवर्धनेन ध्वन्यालोकस्य चतुर्थोद्योते अर्थानन्त्यम् अधिकृत्य बहुधा विवेचनं कृतं। प्रतिभाप्रभावात् तत्र नवत्वम् आयातीति तेषां सिद्धान्तः। यदि कविः प्रतिभावान् भवति तदानीं स प्राचीनमपि पद्यं नूतनत्वेन प्रतिपादयितुं समर्थः भवति। अयं सिद्धान्तः आनन्दवर्धनाचार्येण बहुभिः उदाहरणैः व्यवस्थापितः। अवस्थाभेदात् नवत्वस्य उदाहरणे कालिदासकृतकुमारसम्भवस्य पार्वतीवर्णनस्यैव अवस्थाभेदात् त्रयः प्रसङ्गाः प्रस्तुताः। एकस्याः एव पार्वत्याः रूपवर्णनं प्रथमं सर्वोपमाद्रव्यसमुच्चयेन, पुनः शम्भोर्नयनगोचरमायन्त्याः, ततश्च विवाहसमये प्रसाध्यमानायाः अवस्थाभेदात् पार्वतीवर्णने मुहुर्मुहुः नूतनत्वं प्राप्यते। नूतनत्वादेतादृशेषु वर्णनेषु पिष्टपेषणम् अथवा पुनरुक्तदोषो न भवति। तेन प्रतिपादितं यत् यत्र प्रतिभावन्तः कवयः भवन्ति तत्र भूयो भूयः नवत्वम् एवायाति। यथोक्तं शिशुपालवधे माघेन क्षणे क्षणे यन्नवतामुपेति तदेव रूपं रमणीयतायाः। अयम् अपरश्च अवस्थाभेदप्रकारो यदचेतनानां सर्वेषां चेतनं द्वितीयं रूपम् अभिमानित्वप्रसिद्धं हिमवद्गङ्गादीनां तच्चोचितचेतनविषयस्वरूप योजनयोपनिबद्धमानम् अन्यदेव सम्पद्यते। यथा कुमारसम्भवे एव पर्वतस्वरूपस्य हिमवतो वर्णनं पुनः सप्तर्षिप्रियोक्तिषु चेतनत्वस्वरूपापेक्षया प्रदर्शितं तद् अपूर्वमेव प्रतिभाति। प्रसिद्धश्चायं सत्कवीनां मार्गः। इदञ्च प्रस्थानं कविव्युत्पत्तये विषमबाणलीलायाः सप्रपञ्चं तेन प्रदर्शितं। कविव्युत्पत्तिदिशा आचार्यानन्दवर्धनेन स्वकीये विषमबाणलीलाग्रन्थे मार्गोऽयं सविस्तरो निरूपितः। चेतनानां बाल्याद्यवस्थाभेदेन अन्यानि रूपाणि तु प्रसिद्धान्येव। चेतनानामप्यवस्थाभेदेऽपि आवान्तरावस्थाभेदैः नानारूपता प्रदर्शिता। धन्यवादः।